सर्वेभ्यो नमः। संस्कृतभाषायां संदृप्तानि सप्तनवीनानि पुस्तकानि मया एषमः अतीतेषु द्वित्रिमासेषु समधिगतानि। तेषु कानिचित् स्थालीपुलाकन्यायेन शीलितानि, कानिचित् इतस्ततो विलोकितानि, केषाञ्चित् केचन प्रसङ्गाः पठिताः, केषुचित् दृष्टिपातमात्रं कृतम्। पुस्तकानि अत्यन्तम् उपादेयानि सन्ति, पठनीयानि सन्ति, किन्तु प्रतिपृष्ठं प्रतिपङ्क्ति यदि पठेयं तर्हि एभिः पुस्तकैः अहमेव निगीर्णः स्याम्। पुस्तकानि एतानि न निगीर्येरन्। कालो न यातो वयमेव याताः, तपो न तप्तं वयमेव तप्ताः इति भर्तृहरेरुक्तेः अहं कालेन क्षपितः मा भूवम् इति कृत्वा यथामति यथाशक्ति क्वचित् चञ्चु प्रवेशमात्रं विधाय, क्वचिच्च आद्यन्तम् अवलोकनं विधाय अध्ययनम् एतादृशपुस्तकानां कुर्वे। महान्ति काव्यानि सन्ति, तानि प्रतिपङ्क्ति पुनः पुनः पठामि। एतेषां पुस्तकानां महत्त्वं न्यूनम् इति न वक्तुमीहे। अनुसन्धातारः एतानि पुस्तकानि पठिष्यन्ति, गहनानुशीलन पुरस्सरं पठिष्यन्ति इति दिङ्मात्रदर्शनमहं करोमि। प्रथमं पुस्तकं वर्तते कुलपति वैयाकरणकेसरी प्रोफेसर् प्रह्लाद प्रधानः इति शीर्षकं वर्तते। पुस्तकस्यास्य प्रणेता अस्य वर्तते आचार्यः ब्रजकिशोर नायकः। अयं विश्रुतचरः पण्डितप्रवरः वर्तते ब्रजकिशोर नायकः। 53 ऊनविंशशततमे वर्षे 1953 इति तमे वर्षे वा गोलवई ग्रामे खोर्धामण्डले लब्धजनिरयं राष्ट्रीय संस्कृत संस्थानतः साहित्याचार्योपाधिं समधिगतवान्। विद्यावारिधिम् उपाधिमपि अनेन उपाधिना वा अयं विभूषितः। कटकस्थ रेभेन्सा विश्वविद्यालये अध्यापनम् अनेन कृतम्। अनन्तरं च श्रीजगन्नाथ संस्कृत विश्वविद्यालये साहित्यविभागे आचार्यपदम् अनेन विभूषितम्। 14 संख्यकानां ग्रन्थानाम् अयं निर्माता वर्तते। 50 संख्यकानां शोधप्रबन्धानां प्रणेता वर्तते। विविध विद्वत् सम्मेलनेषु भागं गृहीतवान्। नैके शोधार्थिनः अस्य मार्गदर्शने शोधोपाधिं लेभिरे। मध्यप्रदेशस्थ संस्कृताकादम्या सम्मानितः। दिल्लीस्थ संस्कृताकादम्यापि अयं पुरस्कृतो विद्वान् वर्तते। प्रकाशकः अस्य पुस्तकस्य वर्तते डॉक्टर अशोक रंजन नायकः। बालीघाट पुरी कोणार्क मार्गः पुरी अस्मिन्नेव वर्षे पुस्तकमेतत् प्रकाश्यतां गतम्। अत्यन्तमेव अभिनन्दनीयः प्रयासः। यतोहि एतादृशस्य पण्डितस्य जीवनचरितं प्रणीतं यद्विषये अवश्यमेव ज्ञेयम्। अहमपि न जानामि स्म इति दुर्भाग्यम्। अहं संस्कृतजगति 60 वर्षेभ्यः सक्रियो वर्ते, किन्तु कश्चन प्रह्लादप्रधानः वैयाकरणकेसरी बभूव उत्कलप्रदेशे, यः खलु श्रीजगन्नाथ संस्कृत विश्वविद्यालयस्य संस्थापककुलपतिरासीत्।
इति ममापि अवधाने नास्ति। छात्रैः, शोधच्छात्रैः, आधुनिकसंस्कृतसाहित्यछात्रैः, आधुनिकभारतीयज्ञानमीमांसा विषयकज्ञानं प्राप्तुकामैः पुस्तकमेतत् अवश्यम् अध्येतव्यम्। अष्टोत्तरशतं पृष्ठेषु पुस्तकं निबद्धम्। लघुपुस्तकं वर्तते। अत्यन्तमेव अभिरामया शैल्या विषयं हृदयङ्गमं कुर्वता विदुषा ब्रजकिशोरनायकेन पुस्तकमेतत् प्रणीतं। ललिता शैली वर्तते। साहित्यपारावारपारङ्गतोऽयं वर्तते ब्रजकिशोरनायकः। शास्त्रज्ञः वर्तते। साहित्ये कृतभूरिपरिश्रमः वस्तुतः वर्तते। शास्त्राणां यानि उद्धरणानि दत्तानि तानि अत्यन्तमेव हृद्यानि। जीवनचरितं तु प्रणीतं। प्रह्लादप्रधानस्य सर्वं यद् अवदानं वर्तते आजन्मनः निधनपर्यन्तं तस्य जीवनयात्रां विषयीकुर्वता अनेन ब्रजकिशोरनायकेन तस्य कृत्स्नम् अवदानं आटीकितं, विवेचितं। किन्तु मध्ये मध्ये संस्कृतशास्त्रज्ञानं, संस्कृतकाव्यानां ज्ञानं, लोकभाषायाः उत्कलभाषायाः साहित्यस्य काव्यानां यद् ज्ञानं तदाश्रित्य यानि अत्यन्तमेव हृद्यानि उद्धरणानि प्रदत्तानि तेन सर्वथा हृद्यं पुस्तकमिदं जातम्। अत्र अयं विशेषः वर्तते यत् आचार्य प्रह्लादप्रधानस्य ये समकालिकाः विद्वांसः तेषामपि उल्लेखः कृतः, तेषामपि अवदानं प्रसङ्गवशात् चर्चितम्। पंडित चिंतामणि मिश्र, पंडित पद्मनाभ मिश्र, पंडित काशीनाथ मिश्र, पंडित सदाशिव दास, पंडित गणेश्वर रथ, पंडित विश्वनाथ रथ, पंडित नरसिंह रथ इत्येवं विधाः पंडिताः ये रामाज्ञा पाण्डेयस्य काशीस्थस्य महावैयाकरणस्य शिष्याः एभिः सार्धं प्रह्लादप्रधानः काश्याम् अधीतवान्। दशोत्तर ऊनविंशशततमे वर्षे अस्य जन्म जातम्। प्रायशः द्विसप्ततिवर्षीयः अयं भौतिकं कायं मुमुञ्च। जातस्य हि ध्रुवो मृत्युर् ध्रुवं जन्म मृतस्य च इति गीतोक्तिं समुद्धरन् ब्रजकिशोरनायकः लिखति। तस्मात् प्रधानमहाभागो वा कथं चिरकालं यावत् स्थातुं समर्थः स्यात्। पञ्चभूतेषु निर्मितं तस्य शरीरं चिरस्थायि। चिरस्थायि इति मुद्रणीयं स्यात्। चिरस्थायि इति मुद्रितम्। एतत्तु मुद्रणदोषः। अयं तु मुद्रणदोषः। पञ्चभूतेषु निर्मितं तस्य शरीरं चिरस्थायि न जातम्। त्वाशीत्युत्तर ऊनविंशशततमे वर्षे 1982 वर्षे ख्रीष्टीये एप्रिल मासे 17 दिनाङ्के प्रोफेसर प्रधानमहाभागस्य जीवनदीपो निर्वापितो भुवनेश्वरे इति तस्य महानिर्वाणमधिकृत्य अनेन लिखितं। 270 वर्षीये वयसि यद्यत् किमपि प्रधानमहाभागेन आचरितं, यास्तस्य उपलब्धयः, यश्च तस्य अध्ययनं लेखनं, नानायात्राः तेन कृताः, कुलपतिपदे कार्यं कुर्वाणेन तेन किं किं विश्वविद्यालयस्य कृते विहितम्। उत्कलविश्वविद्यालये आचार्यपदमलं कुर्वाणेन कथं तेन स्वकीया वैदुषी प्रमाणीकृता इति सर्वम् अत्र अध्ययनपुरस्सरं विवेचितं। परिश्रमः कृतः। यत् प्रामाणिकं सतथ्यं विवेचनं जीवनचरितविषयस्य प्रह्लादप्रधानस्य अत्र विहितम्। शान्तिनिकेतनम् अयं गतवान्। तत्र चीनभवने स्थित्वा बौद्धदर्शनविषये गवेषणां कृत्वा उत्कलप्रदेशं प्रत्यावृत्य तत्र रेवेन्शा महाविद्यालये उडिया संस्कृतविभागे कार्यं कुर्वाणः स्वकीयस्य शान्तिनिकेतने विहितस्य अध्ययनस्य
उपयोगम् असौ कृतवान्। नानकिंग विश्वविद्यालये चीनदेशस्थे हिंदी संस्कृत विभागे अध्यापनार्थम् अतिथ्याचार्यत्वेन अयं स्थितवान्। बौद्धदर्शनविषये महत्कार्यं तेन तत्र स्थित्वा विहितम्। अनन्तरं च रेवेन्शा महाविद्यालये सम्बलपुरं प्रति बालेश्वरं प्रति च गत्वा तत्र अध्यक्षकार्यं विहितवान्। अष्टपञ्चाशदुत्तर ऊनविंशशततमे ख्रीष्टाब्दे उत्कल विश्वविद्यालये संस्कृतविभागे आचार्यपदम् अलङ्कृत्य 12 वर्षाणि तत्र स्थितः। अनन्तरं च एकाशीत्युत्तर ऊनविंशशततमे वर्षे एकनव अष्ट एकतमे वर्षे क्रैस्तवे वर्षे श्रीजगन्नाथ संस्कृत विश्वविद्यालयस्य प्रथमकुलपतित्वेन अयं नियोजितः। सर्वे शिक्षाविदः संस्कृत संस्कृतोपासकाः प्रफुल्लिताः अस्य अनया नियुक्त्या स्वाभिनन्दनं बहुशः एतस्य कृतम् इति सतथ्यमत्र उट्टङ्कितम्। नीलं संजीव रेड्डी महाभागः राष्ट्रपतिः एनं सोपस्थित्या सभाजितवान्। पुस्तकमिदं 22 प्रकरणेषु अध्यायेषु वा विभाजितं वर्तते। जन्मस्थानं, जन्मकालः, पितरौ जीवनचरित विषयस्य प्रहलादप्रधानस्य, बाल्यं, माध्यमिकशिक्षा, महाविद्यालयीय शिक्षा, तस्य सहपाठिनः सतीर्थ्या विश्वविद्यालये तस्य अध्ययनं, शान्तिनिकेतने तदीयः गवेषणा, तस्य चीनयात्रा, चीनदेशात् प्रत्यावर्तनं, तस्य सेवाकार्याणि, शिक्षणकार्यं, भीमभोई महाभागं महिमधर्मं च उपजीव्य तस्य चिन्तनम् इति एकं प्रकरणं वर्तते। हिन्दीसाहित्यपत्रिकासु प्रधानमहाभागस्य सुचिन्तिताः लेखाः उत्कलभाषासाहित्यं प्रति प्रधानमहाभागस्य अवदानम् अथर्ववेद पैप्पलादशाखायाः तेन कृतं सम्पादनम्, तस्य शिष्यमण्डली, शिष्यैः सह तस्य सम्पर्कः, शिष्याणां तेन कृतं संवर्धनम्, विविधसंस्थाभिः तस्य सम्बन्धः, तस्य तेन कृताः सांस्कृतिकाः निबन्धाः, तस्य पुस्तकागारः इत्यपि अत्यन्तमेव महत्त्वपूर्णः विषयः अत्र विवेचितः। तेन प्राप्ताः सम्मानाः, पुरस्काराः वा बौद्धदर्शनं प्रति तस्य विशिष्टः आग्रहः। अयं विशेषः प्रायशः ये संस्कृतपण्डिताः भवन्ति ते बौद्धदर्शन बौद्धपरम्पराविषये तथा आस्थाशीलाः न भवन्ति। किमर्थं प्रतिपक्षमतम् उद्धरणीयम् इति एकेन महापण्डितेन कथितम्। मया क्वचित् गोष्ठ्यां प्रश्नः उपस्थापितः यद् व्याकरणपरम्पराम् अधिकृत्य भवान् विवेचनं करोति, आधुनिकैः भाषाविद्भिः तुलनां करोति, किन्तु बौद्धपण्डितैः बौद्धदार्शनिकैः एतादृशाः विचाराः ये प्रकटिताः तेऽपि अत्यन्तमेव गम्भीराः सन्ति। तेन महापण्डितेन कथितं यत् किमर्थं विमतम् अध्येयम्। इयं तु वस्तुतः समीचीना दृष्टिर्नास्ति, किन्तु अयं विवेच्यः महाभागः प्रह्लादप्रधानः बौद्धदर्शनं प्रत्यपि आग्रहशीलः आसीत्, वैयाकरणः आसीत् इत्यपि सत्यम्। तस्य समग्रं घटनाचक्रं तेन सम्बद्धम् अत्र विवृतं वर्तते। बौद्धदर्शनं प्रति एतस्य अवदानमपि गवेषितं, परिचाययितं च वर्तते। कुलपतिरूपेण तस्य यदवदानं वर्तते तस्यापि परिचयः अत्र ब्रजकिशोरनायकेन साधु अत्र विहितः।
बौद्धधर्मदर्शनविषये यत् कार्यम् अनेन कृतं, राहुलसाङ्कृत्यायनस्य या परम्परा आसीत्, सा पुनरुज्जीविता अनेन। अभिधर्मसमुच्चयः, अभिधर्मकोशमहाभाष्यस्य संस्कृते अनुवादो न वर्तते इति कृत्वा अनेन अभिधर्मसमुच्चयस्य चीनभाषातः पुनरपि संस्कृते अनुवादः प्रह्लादप्रधानेन विहितः। ततः राहुलसांस्कृत्यायनविहितस्य हिन्दीभाषायाः अभिधर्मसमुच्चयग्रन्थस्य पुनः प्रकाशनम् अनेन कारितम् इति उल्लेखः क्वचित् वर्तते, किन्तु तथा नास्ति। अ, राहुलसंस्कृत्यायनविषये अत्र लिखितं वर्तते, किञ्चित् लिखितं वर्तते, किन्तु यत् सर्वं कार्यं शान्तिनिकेतने चीनदेशे च एतेन कृतं, तत् स्वप्रदेशे प्रत्यावृत्य अनेन समेधितं संवर्धितम् इति सत्यम्। चीनदेशे स्थित्वा संस्कृतस्य, न केवलं संस्कृतस्य, हिन्दीभाषायाः अपि अध्यापनं प्रह्लादप्रधानेन कृतम् इत्यपि अत्यन्तमेव स्पृहणीयं वर्तते। तस्य चरितं वा अयं कश्चन स्पृहणीयः विशेषः एतस्य चरिते वर्तते, यत् उत्कलभाषायाः पण्डितः वर्तते, उत्कलभाषासाहित्यस्य काचन नेपुणी वर्तते, वेदुषी वर्तते, संस्कृतस्य पण्डितोऽपि वर्तते एव, किन्तु हिन्दीभाषा ज्ञानं वर्तते। हिन्दीभाषायां लेखाः बहवः तेन लिखिताः, ते अत्यन्तमेव स्तरीयपत्रिकासु प्रकाशिताः इति बहुभाषाभिज्ञत्वं कश्चन गुणः वर्तते, स्पृहणीयः गुणः वर्तते। एतादृशाः अपि पण्डिताः स्वल्पाः भवन्ति। वयं संस्कृतेनैव वदामः, केवलं संस्कृते लिखामः इति आग्रहशीलाः सन्ति, किन्तु तेषाम् अवदानं किम्? शास्त्राणाम् उद्धाराय तैः किं कृतं? स्वभाषया यदि न लिखति, स्वभाषया शास्त्रविशेषस्य विवेचनं कर्तुं यदि न पारयति, तर्हि पाखण्डं करोति, यतोहि अधिगमो नास्ति। मातृभाषया यदि स्पष्टीकर्तुं न शक्नुयात्, केवलं चिरायितं करोति, टुकाचरितं करोति, तर्हि तथा स्पृहणीयत्वं तस्य नास्ति। बहुभाषाभिज्ञत्वं, बहुभाषा कथनं, बहुभाषासु स्पष्टीकरणम् इति अत्यन्तमेव अपेक्षितं वर्तते। अयं गुणः अस्य पण्डितस्य वर्तते इति अत्र विशेषः। प्रह्लादप्रधानस्य यः पारिवारिकं जीवनं वर्तते, तस्य पिता, तस्य माता, तस्य सन्ततयः, विविधभाषाज्ञानं यद् वर्तते, तस्य या रचनावली वर्तते, कल्पना इति हिन्दीभाषायाः अत्यन्तमेव समुद् समुद्धरणीया पत्रिका काचन आसीत्, इदानीं तु न निस्सरति, हैदराबादतः प्रकाश्यते स्म। स्मरणीया पत्रिका वर्तते। तस्यां पत्रिकायाम् आजकल इति पत्रिकायाम् एतस्य लेखाः प्रकाशिताः। उत्कलभाषायाः पौरुषझङ्कार, श्रीमन्दिर, प्रजातन्त्र, डगर, भंज, प्रदीप, समाज, सहकार, चतुरंग प्रभृति पत्रिकासु अस्य सुचिन्तिताः पाण्डित्यपूर्णाः लेखाः प्रह्लादप्रधानस्य प्रकाशिताः भवन्ति स्म। अस्य ये ग्रन्थाः सन्ति, अभिधर्मसमुच्चयस्य सम्पादनम्, अनुवादः, अभिधर्मकोशभाष्य सम्पादनं, धम्मपदस्य अनुवादः दीर्घभूमिकासहितः। अनुवादः कस्यां भाषायाम् इति अत्र न लिखितम्। गुह्यसिद्धिः एतस्य ग्रन्थस्य सम्पादनं, रुद्रसुधानिधिः इति एतस्य ग्रन्थस्य सम्पादनं, साहित्यायनम् इति प्रबन्धग्रन्थः, कविश्रीमाला, गङ्गाधर मेहरा इति एतस्य श्रृङ्खलायाः सम्पादनं, कविश्रीमाला कालिन्दीचरण पाणिग्रही एतस्य सम्पादनं, पालिभाषायाः समस्याः इति विषयमधिकृत्य लेखनम् इति महान्ति कार्याणि लेखनविषये प्रह्लादप्रधानस्य सन्ति। महाप्रयाणस्य यथा चित्रणं, निरूपणं ब्रजकिशोरनायकेन कृतं। समग्रमपि पुस्तकं लघुपुस्तकं वर्तते, किन्तु साभिनिवेशं प्रणीतम्, अध्ययनं कृत्वा प्रणीतम् इति गुणः। प्रायशः जीवनचरितं लिखन्ति, किन्तु इतस्ततः तथ्यानि संकलय्य लिखन्ति। अस्य तु प्रामाणिकं प्रत्यक्षं ज्ञानं वर्तते। यद्यपि असौ पण्डितः इदानीं नास्ति, प्रह्लादप्रधानः, किन्तु तस्य महाप्रयाणविषये अत्यन्तमेव
भावविह्वलतया चित्रणं कृतम्। अयं यथा अहं जानामि ब्रजकिशोरनायकः अत्यन्तमेव भावनाप्रवणः वर्तते। कविरपि वर्तते, बहूनि काव्यानि अनेन प्रणीतानि। संस्कृते अस्य अनेके ग्रन्थाः पूर्वं प्रकाशिताः, दृष्टाः मयापि पूर्वं चर्चिताः सन्ति। किन्तु प्रह्लादप्रधानस्य महानिर्वाणं चर्चयन् वर्णयन्नसौ उत्कलकविताः उद्धरति यथा उद्धरति। कस्मिन् समये कस्य आविर्भावो भवेत्, कस्मिन् समये च कस्य तिरोधानं भवेत् इति स एव भगवान् जानाति। कविवर्येण राधानाथेन कथितं यत् रहि नाहि केहि रहिवे नाहिटि भवरंग भूमि तले सर्वे निज निज अभिनय सारि बाहुडिवे काल बले इति राधानाथस्य उत्कल छन्दः अत्र उद्धृतम्। सर्वे नैव तिष्ठन्ति अस्मिन् भवरंग भूमि तले सर्वे निजं निजम् अभिनयं कृत्वा कालबले प्रवाहिताः भवन्ति इति अत्र कथितम्। गंगाधर मेहरस्य अनन्तरम् इंदुमती महाकाव्यात् छन्दः उद्धृतम्। जीवन प्रदीप जलु थाये देहे आयुष तैल थिवायाए आयुष तेल सबु निशेषित हेले निर्वाण से होई आए। जीवन प्रदीपः आयुष तेले निशेषिते निर्वापितः आयुषः तैलं सर्वं निशेषितं जीवन प्रदीपो निर्वापितः इति अत्र कथितम्। इति हृदयंगम कर्णसमर्था शैली अस्य ग्रन्थस्य वर्तते। विशेषतः एतस्मात् कारणात् अहम् अभिनन्दनं करोमि यत् निस्वार्थसेवाभावनया पुस्तकमिदं प्रणीतं, निस्वार्थसेवाभावनया प्रकाशितम्, स्वप्रयत्नेन प्रकाशितं, स्वायासेन प्रणीतम्। अत्र कः स्वार्थः? केवलं सारस्वतसाधना एव अत्र कारणं वर्तते। विस्मरणीयः विद्वान् इदानीं विस्मर्यते इति कृत्वा प्रणीतम्। अयं ब्रजकिशोरनायकः सेवानिवृत्तः वर्तते। क्वचित् क्वचित् रुग्णो भवति इत्यपि मया ज्ञायते, किन्तु सारस्वतसेवायै अस्य यः आग्रहः वर्तते तद्वशात् पुस्तकमिदं तेन प्रणीतम्। अस्य सर्वथा अभिनन्दनमहं करोमि। द्वितीयं पुस्तकं वर्तते कारोना कम्पशतकम्। कारोना जीवाणुमधिकृत्य बहूनि काव्यानि मया दृष्टानि, प्रायशः विवरणप्रधानानि भवन्ति। कति संख्याकाः जनाः मृताः, किं किं जातमिति विवरणं तत्र छन्दोबद्धं विधाय प्रदीयते। प्रकाशनानि भवन्ति, उत्साहः वर्तते कवीनां, नवीनं विषयम् आदाय लिखामः इति संरम्भः वर्तते तेषां, स्पृहणीयः संरम्भः भवतु तत्। किन्तु इदानीम् एतत् काव्यम् आगतम्। केचन तत्कालं लिखन्ति, अहं तु तत्कालं किमपि लिखित्वा न तथा पारयामि। महान् विनाशः जातः, महती विनष्टिः जाता, उद्वेलितोऽहम्, किन्तु तत्कालं किं लिखामि? तत् विवरणं स्यात्। तत्र यथा वृत्तपत्रेषु संख्या दीयन्ते तथा विवरणकाव्यं तद् भवेत्। यदा चेतसि आत्मसात् कृत्वा विषयः कदाचित् परस्तादुच्छलति तदा काव्यं क्वचित् रच्यते, तत् काव्यं काव्यं भवति। अरुणरञ्जनमिश्रेण कारोना कम्पशतकं प्रणीतम्। कारोना कारणात् तदानीन्तने काले यः कम्पः सञ्जातः, इदानीं यः बृहत्कम्पः भवति, स्मारं स्मारं तत्सर्वं सहृत्कम्पः अत्र अनुभूयते। काचन अनितरसाधारणी शैली वर्तते अरुणरञ्जनमिश्रस्य, मया पूर्वमपि उक्तं तत् केशवचन्द्रदाशं क्वचित् क्वचिदयं स्मारयति। उत्कलभाषायाम् आधुनिक्यः याः कविताः सन्ति तासां छाया अत्र अनुभूयते। नवीना या शैली वर्तते, उत्तराधुनिकशैली या वर्तते, पोस्ट मॉडर्न
साहित्यं यद्वर्तते तस्य प्रतिबिम्बः अत्र समुच्चलन् प्रतिभाति। पठनीयं वर्तते समग्रमपि काव्यं, प्रतिपङ्क्ति पठनीयं वर्तते इति तु सत्यम्। बिम्बविधानं नवीनं वर्तते, परिकल्पनाः नवीनाः वर्तन्ते, क्वचित् चेतना प्रवाह शैली समुच्चलति। या वर्जीनिया वुल्फ महोदयायाः उपन्यासेषु कथासु वा जेम्स जॉयस वर्यस्य यूलिसिस् उपन्यासे वा आसीत् तादृशी शैली केशवचन्द्रस्य काव्येषु विशिष्य तस्य उपन्यासेषु विशिष्य समुल्लसति। तादृशी शैली मनुष्यस्य चेतनायां किं किं समुच्चलति इति चित्रणं विधीयते। अन्तर्जगत् तत्र प्रतिपङ्क्ति अभिव्यक्तिमुपायाति इति काचन शैली वर्तते। तत्र प्रतीकविधानं नवायते। मा गच्छ गृहात् बहिः पथि पथि सा नाविका प्रतिपालयति। तस्याः स्पर्शमात्रेण कार्यालयमार्गः पिण्डीभूतरुधिराणां नदी। नाविका सा अद्भुतं प्रसिति। तस्याः निश्वासे नर्कनद्याः जलकणाः हासे मुखान्मुखपटभ्रंशः आलिङ्गने परजन्मचित्राली दर्शनम् वचने पुष्पशाखाभ्यः दोलायितानां सर्पाणां रोहिताश्वकपोलचुम्बनम् नयने च क्रौञ्च रक्तदर्शनलोभः। सर्वथा नवीनाः बिम्बाः नवीनानि उपमानानि सन्ति, किन्तु बहूनि उपमानानि बिम्बाः वा विपर्यस्ततया अत्र सङ्कलय्य उपस्थापिताः। तैः कश्चन अर्थः ध्वन्यते इति ध्वनिविशेषकाव्यं कारुणाकम्पशतकम् वर्तते। विपणिषु न बालाः न बालकाः चुल्यां भ्राष्टं रक्तवर्णम् उत्कारनलं दूरे पतितं दोसा ज्वलति भोक्ता पार्श्वे नागच्छति रक्तनेत्रैर्हसन्ति श्मशानपालकाः भयेनोच्चैः क्रन्दन्ति मलयपर्वतवृक्षाः कर्मभ्यो वारिता गृहपरिचारिकाः कारणाम्रसङ्ग्रहाय गताः गृहस्वामिनामात्मनां चर्म चटकस्वरूपाणि वृक्षेषु दोलायमानानि दृष्ट्वा शङ्कितास्ताः। आम्राणि न पतन्ति मुखेषु पतन्ति आत्मक्षिप्ताः लोष्ट्राः इति नवीना अभिव्यक्तिशैली वर्तते। साङ्केतिकाः अभिप्रायाः सन्ति। तत्र अर्थततयः अवगमनकाले निस्सरेयुः इति अनुमातुं शक्यते। बहूनि उद्धरणानि न दातुं शक्नोमि, किन्तु नवीनता या वर्तते शैल्याः सा आकर्षति चित् न चर्मचटी न कुक्कुटी पक्षिण्याः शवयात्रा यदा अग्रे चलति जनानां पादसन्धिषु लुक्का इतस्तस्याः शावकोऽपि मातुश्चञ्चौ एव लग्नं स्वास्तित्वमनुधावति जना वदन्ति रामो रामो रामः मामा स वदति तदा पथि न धान्यं न गोधूमः धवलतण्डुलानां विच्छूर्णं तस्य पादयोः पतति इति किञ्चित् चित्रं वर्तते। शब्दचित्राणि बहूनि सन्ति। एतादृशानि शब्दचित्राणि सन्ति, अत्यन्तं साङ्केतिकानि सन्ति। यथा चित्रकला या आधुनिकी चित्रकला वर्तते तत्र साङ्केतिकानि दृश्यानि भवन्ति, तथा दृश्यान्यत्र एवमेव साङ्केतिकानि साभिप्रायाणि काचन शब्दैः समुपस्थापितानि। आयुषो भ्रष्टनूपुराणि नासाग्रस्य हीरापुष्पं वदति स्म समयः शून्यनदीकूलं सर्वस्य नापि कदा कस्यचित् क्षेत्रज्ञस्य नदीशय्यायां पतितानि नपुंसकनक्षत्राणां पादचिह्नानि आकाशमुखे न संभृतानि गोपनाक्षराणां पत्राणि कपोताः क्षेत्रेषु वितरन्ति
आयुषो भ्रष्टनूपुराणि इति काव्यानि एतादृशानि अत्र सन्ति। 100 काव्यानि सन्ति इति कृत्वा शतकं चारुणाकम्पशतकम् इति पञ्चदशोत्तरशतम् एतादृशानि काव्यानि सन्ति। किन्तु तादृशं शतकमिदं नास्ति। यथा शतककाव्यानि प्रणीयन्ते स्म, इदानीमपि प्रणीयन्ते, तथाविधानि काव्यानि अत्र न सन्ति। अयमपि नवीनः यः पदक्षेपः सः अवश्यमेव विचारणीयः। संक्षेपेणैव कानिचित् पुस्तकानि इदानीं चर्चये। उपासनाशतकम् इति पुस्तकम् आचार्य ब्रजकिशोर स्वामी वर्येण आचार्य ब्रजकिशोर स्वामी वर्यस्य प्रधानसम्पादकत्वे प्रकाशितम्। अस्य हिन्दी भाषानुवादः सम्पादनं च त्रिलोचन प्रधानवर्येण कृतम्। इन्दिरागान्धी राष्ट्रीयकलाकेन्द्रस्य क्षेत्रीये कार्यालये क्षेत्रीयकेन्द्रे वा वाराणस्याम् अयं त्रिलोचन प्रधानः कार्यरतो वर्तते। एतद् उपासनाशतकम् अतिबडि श्री जगन्नाथ गोस्वामी प्रणीतं वर्तते। भगवतः जगन्नाथस्य उपासना अत्र विषयः वर्तते। मूलग्रन्थः, तस्य भाषार्थः, संस्कृतटीका, त्रिलोचनी हिन्दी व्याख्या च अत्र विहिता। काव्यं ये जगन्नाथोपासकाः सन्ति ते अवश्यमेव पठनीयम्। स्वराडन्तः संस्थौ तदनु रसचक्रोपरि गतौ तदाधारे पीठे रसदश विभेदे निवसत विराडन्तः संस्थौ तदनु भुवनोर्द्वे विलसत तदा राधा कृष्णौ क्षणमेव भजिष्यामि धरणौ इति राधाकृष्ण विषये अत्यन्तमेव भक्तिभाव समन्वितं काव्यं वर्तते। किन्तु तत्र षोडशार्चक्रं मूलाधार स्वादिष्ठान मणिपुर अनाहत विशुद्धि चक्रादीनां यत् यः उल्लेखः वर्तते तस्य टीकाकारेण विवृतिर्विहिता इति स्पृहणीयः अभिनन्द्यः प्रयासः अयं वर्तते। इदमपि पुस्तकम् एषमः प्रकाशितं वर्तते किशोरविद्यानिकेतनतः वाराणसीतः एषमः एतत् पुस्तकं प्रकाशितं। करुणाकम्पशतकस्य प्रकाशनविषये मया क्वचित् सूचना न दत्ता। तद्विषये अपि विषयान्तरं विधाय पुनरुपक्रमं करोमि। अस्य पुस्तकस्य सम्पादकः शशिभूषणमिश्रः वर्तते। शशिभूषणमिश्रस्य सुचिन्तिता आङ्ग्लभाषायां भूमिका, अनन्तरं च परिशिष्टेपि पुनः तस्य विवेचनम् अत्र वर्तते। दि बनारस् मेर्केण्डैल् कम्पनी, महात्मा गान्धी रोड, कोलकाता इत्यस्मात् प्रकाशनात् एषमः पुस्तकमिदं प्रकाशितं वर्तते। झञ्झावातः इति अपरं पुस्तकं वर्तते। खलील् जिब्रान् इति कश्चन अत्यन्तमेव प्रसिद्धः कथाकारः, दार्शनिकः कथाकारः वर्तते। जीवनदर्शनं कथाभिः व्यनक्ति अयं खलील् जिब्रान् महोदयः। तस्य हृदयस्पर्शक्षमा प्रेरकभावकथा तूफान इति संज्ञप्ता हिंदी भाषायां, ततो झञ्झावातः इति शीर्षकेण सम्पाद्य अनूदिता संस्कृतभाषायां प्रदीपशर्मणा लुय्टेलोपाव्येन प्रदीपशर्मणा अभिनन्दनीयः प्रयासः कृतः। 2020-तमे वर्षे TR पब्लिशर्स् एंड डिस्ट्रीब्यूटर्स् वाराणसीतः पुस्तकमिदं प्रकाशितम्। आचार्यवर्येभ्यः महाकविभ्यः रमाकान्तशुक्लेभ्यः पुस्तकमिदं समर्पितम्। अत्र केन्द्रीय संस्कृत विश्वविद्यालय लखनऊ परिसरस्य धर्मेन्द्र कुमार झा वर्यस्य शुभाशंसा वर्तते। एवं च खलील जिब्रानस्य भूमिकायाम् अनुवादकेन परिचयः प्रदत्तः।
अनन्तरं च दश तस्य कथाः अत्र संस्कृते सरलसरलया गिरा अनूद्य प्रस्तुताः सन्ति, पठनीयाः कथाः सन्ति सर्वाः अपि। अयमपि प्रयासः सर्वथा अभिनन्दनार्हः वर्तते। बालकृष्ण शर्मा ग्वालियर नगर संस्थः विद्वान् वर्तते। तस्य नवीनं पुस्तकं भवभूतिरूपकविमर्शः इति शोधकृतिरियं वर्तते। वायुनन्दनपाण्डेयवर्याय समर्पिता वर्तते। प्रथमं संस्करणम् एषमः प्रकाशितम्। अमन प्रकाशन पन्नालाल साहित्याचार्य मार्ग जवाहरगंज वार्डे सागरम् इति प्रकाशनात् पुस्तकमिदं प्रकाशितं वर्तते। नोनिहाल गौतम वर्यः प्रतिष्ठितो युवा पंडितः वर्तते। तस्य भूमिका अत्र लसति। मुरली मनोहर पाठक वर्यः सम्प्रति कुलपतिर्वर्तते लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये। तस्य शुभाशंसनं वर्तते। एतत्स्वरं यदि वर्तते तर्हि पुस्तकं तु रुचिरं स्यादेव। रहस्यबिहारी द्विवेदिनापि अत्र शुभाशंसा प्रदत्ता इति ग्रन्थकारेण आत्मनिवेदन पुरस्सरम् अस्य विषये स्वकीयम् अनुचिन्तनं प्रस्तुतं। भवभूतेः रूपकाणां साकल्येन अनुशीलनं तत्र कृतम्। उदाहरणानि बहूनि भवभूतेः रूपकेभ्यः प्रदत्तानि सन्ति। अयमपि शोधछात्राणां कृते उपादेयः प्रयासः। पूर्णचन्द्र उपाध्यायः योग्यः विद्वान् वर्तते। अनुवादकः अत्यन्तमेव प्रशस्यः वर्तते। तस्य कथानाम् अनूदितानां मौलिकानां च कथानां सङ्कलनम् इदानीमेव प्रकाशितम्। अभिनवकथासञ्चयनम्। अयम् आचार्यः वर्तते। संस्कृतविभागाध्यक्षः राजकीय महाविद्यालये बूंदी नगरस्थे वर्तते। महती सेवा अस्य वर्तते। संस्कृतं प्रति सुनिबद्धा सुदृढा अस्य आस्था वर्तते। शोधकार्याण्यपि अनेन बहूनि विहितानि। रचनात्मकमपि लेखनं करोति। काव्यानि तु न रचयति इति तु शोभनं, किन्तु गद्ये बहु अनेन लिखितं। गद्यमस्य गद्यं निर्वद्यं प्रायशः भवति। अत्र अभिराज राजेन्द्र मिश्र वर्याणां नान्दीवाक् वर्तते अस्य पुस्तकस्य। इदं न मम इति शीर्षकेण पूर्णचन्द्रोपाध्यायस्यापि उपोद्घातः वर्तते। अनन्तरं च मदीयापि भूमिका अत्र वर्तते। एतत् सर्वं साध्यवसायं संकलय्य अस्मिन् पुस्तके 14 मौलिककथाः स्वकीयाः पूर्णचन्द्रोपाध्यायेन गुम्फिताः सन्ति। अनन्तरं च 18 अनुदिताः कथाः। अनुदिताः कथाः प्रायशः राजस्थानी भाषातः वर्तन्ते। संस्कृतप्रतिभायां काश्चन पूर्वं प्रकाशिताः सन्ति। मौलिकीषु कथासु सरलता वर्तते। बालप्रबोधनशैली तत्र वर्तते। राजस्थानी भाषायाः या कथा अनुदिताः सन्ति ताः सामाजिकविषयान् गहनतया अनुभावयन्ति। सर्वथा प्रशस्यः प्रयासः पूर्णचन्द्रोपाध्यायस्य वर्तते। अनन्तरं च अत्यन्तमेव विवेचनार्हा काचन कृतिर्वर्तते। विशिष्टा इयं कृतिर्वर्तते। इदानीमेव प्रकाश्यतां गता धर्मचक्रप्रवर्तनम् इति बुद्धस्य जीवनमधिकृत्य रचितं संस्कृतनाटकं। प्रणेता अस्य वर्तते सुविश्रुतः प्रख्यातो विद्वान् वसन्तकुमार भट्ट महोदयः। पूर्वनिदेशकः भाषा साहित्य भवनं गुजरात विश्वविद्यालये अहमदाबादस्थे केन्द्रीय संस्कृत विश्वविद्यालयेन प्रकाशितं वर्तते। प्रधान सम्पादकः आचार्य श्रीनिवास वरखेड़ी अस्य पुस्तकस्य भवति। तस्य भूमिकापि अत्र विलसति। बुद्धस्य समग्रं जीवनं विषयीकृतं, किन्तु अद्भुतं पुस्तकं वर्तते।
शोधप्रबन्धोऽपि समग्रः बुद्धस्य जीवनमधिकृत्य अत्र विश्रान्तः। नाटकं तु वर्तते, परिपूर्णं नाटकं वर्तते इति तु सत्यम्, अध्येतव्यं नाटकं वर्तते, किन्तु यथा अनुसन्धानं कृत्वा बुद्धस्य समग्रं जीवनं गवेषितं, जातकसाहित्यम् अधीतं, त्रिपिटकसाहित्यम् अधीतम्, अवधानसाहित्यमपि अधीतम्, अन्यानि यानि कार्याणि बुद्धचरितविषये कथासाहित्यं वा स्यात्, नाटकं धर्मानन्दकोसम्बी प्रणीतं वा वर्तते, प्रफुल्ल गढपाल वर्येण तस्य संस्कृतभाषायाम् अनुवादः कृतः, तत्सर्वम् अधीत्य स्वकीयाः परिकल्पनाः बुद्धस्य विषये याः सन्ति ताः विनियोज्य नवीना इयं रूपककृतिः आचार्येण वसन्तकुमार भट्ट महोदयेन प्रणीता। यथा महाविद्वान् वर्तते तथैव रूपकप्रणयने स्वकीयं पाटवं प्रकटीकरोति। प्रयोगे अस्य साधुता परीक्षणीया वर्तते, यतो हि रङ्गप्रयोगे नाटकं कथम् आत्मानम् आविष्कुर्यात् इति अन्या कथा वर्तते, किन्तु यथा परिकल्पना वर्तते बुद्धस्य विषये नाट्यकारस्य, अस्माकं कश्चन प्रियः उपन्यासकारः वर्तते प्रदीप गर्ग महोदयः, तेन कश्चन अत्यन्तमेव मार्मिकः उपन्यासः प्रणीतः हिंदी भाषायां, सोऽपि ऐषमः प्रकाशितः, तद्विषये मया अन्यदा चर्चा कृता वर्तते। तत्क्रमे सर्वथा पठनीया विशिष्टा काचन कृतिरियं वर्तते। नाट्यशास्त्रस्य नियमाः अपि अत्र पालिताः, क्वचित् क्वचित् आधुनिकनाटकस्य शैली अपि अनुसृता, यतो हि अङ्कस्य नानादृश्येषु विभाजनम् इति आधुनिकी काचन रीतिर्वर्तते। अङ्के पूर्वं प्रवेशकस्य विष्कम्भकस्य वा निवेश इति पारम्परिकी नाट्यशास्त्र निर्दिष्टा रीतिर्वर्तते, सापि क्वचित् अनुपालिता। प्रथमाङ्केऽपि विष्कम्भकः अत्र योजितः, प्रायशः प्रथमाङ्के विष्कम्भो वा न भवति संस्कृतनाटकेषु, यतो हि या घटना पूर्वं जाता, या घटिताः स्युः, तासां सूचनायै प्रवेशको विष्कम्भको वा अङ्कद्वय मध्ये निवेश्यते इति आचार्याः आमनन्ति। अतएव प्रथमाङ्के विष्कम्भको न स्यात् इति काचन परम्परा वर्तते। अत्र प्रथमाङ्के विष्कम्भकः वर्तते, विस्तृतः विष्कम्भः वर्तते। प्रयोगे कथं एतादृशस्य सुदीर्घस्य विष्कम्भकस्य मञ्चे प्रायशः चतुष्पृष्ठात्मकस्य निवेशः स्यात् इति तु चिन्त्यम्। ये प्रयोगदक्षाः रङ्गकर्मनिष्णाः सन्ति ते चिन्तयेयुः यत् कथं प्रयोगे एतादृशस्य दीर्घाकारस्य नाटकस्य अत्र गर्भाङ्कोऽपि विलसति। पञ्चमे अङ्के नानाविधाः प्रयोगाः सन्ति, काचन नवीनाः परिकल्पनाः, नवीनानि पात्राणि कानिचित् सन्ति। शारिपुत्रोऽपि वर्तते, मोद्गल्यायनोऽपि वर्तते, आनन्दस्तु वदन्तः आनन्दः पट्टशिष्यः बुद्धस्य सः वर्तते एव। बुद्धस्य वचनानि प्रामाणिकतया मध्ये मध्ये संकीर्तितानि सन्ति। श्लोकरचना साध्वी वर्तते। परिशिष्टे त्रिपिटकेषु यज्जीवनचरितं वर्तते तस्य परिचयः प्रदत्तः। बौद्धसाहित्ये बुद्धस्य यज्जीवनचरितं वर्तते तस्य विषये अनुसन्धानपूर्वकम् अत्र गवेषणात्मकः प्रबन्धः एव विनियोजितः वर्तते। बुद्धः कञ्चन वृद्धं, सिद्धार्थः राजकुमारः सिद्धार्थः कञ्चन वृद्धम्, अनन्तरं च कञ्चन रोगिणम्, अनन्तरं च काञ्चन शवयात्रां वीक्ष्य विरक्तो जातः इत्यपि प्रसङ्गः अत्र उल्लेखितः।
अनन्तरं च रोहिणीं नदीम् अधिकृत्य जलविषयकः यः विवादः आसीत् द्वयोः गणराज्ययोः मध्ये बुद्धश्च तत्र युद्धस्य प्रसङ्गो मा भूत् इति आग्रहशीलो आग्रहशील आसीत् राजकुमारः सिद्धार्थः। ते गणराज्यजनाः स्वस्वाभिमानवशात् मिथ्या गौरवभावनया वा तस्य सदुपदेशं न शृण्वन्ति स्म। इत्यस्मात् कारणात् असौ विरज्यते स्म। इत्यस्मात् कारणात् असौ प्रव्रजितः राजकुमारः सिद्धार्थः इत्यपि त्रिपिटकेषु प्रसङ्गः वर्तते। एतत् प्रसङ्गद्वयमपि भट्टमहोदयेन नाटकेऽस्मिन् निवेशितं विचारणीयं वर्तते। यतोहि अम्बेडकर महोदयः एतत् मनुते यत् वृद्धस्य रोगिणः शवस्य वा दर्शनेन विरज्यते स्म असौ इति तु केवलं कथामात्रं वर्तते, वस्तुस्थितिर्नासीत्। वस्तुतः राजकुमारः सिद्धार्थः युद्धस्य निवारणाय उद्योगशीलः आसीत्। गणतन्त्रयोर्मध्ये द्वयोः गणराज्ययोः मध्ये युद्धसम्भावनां निराकर्तुम् असौ प्रयत्नशीलः आसीत्, किन्तु ते तस्य वचनं न शृण्वन्ति स्म। इति कारणात् असौ किमर्थं मम वचनम् एते न शृण्वन्ति, कथं मम वचनं प्रति जनं सङ्क्रान्तः स्यात्, मयि काचन न्यूनता वा स्यात्, तेन एते न विश्वसन्ति, तेन एते प्रत्यायिताः न भवन्ति इति कृत्वा असौ प्रवृज्यां गृहीतवान् इत्यपि तद्विषये वर्तते त्रिपिटकेषु सूचना। किन्तु अत्र माण्डव्यः वर्तते, विदूषकोऽपि अत्र वर्तते इति आधुनिकी या प्रयोगरीतिर्वर्तते तस्याः अपि अत्र अवधानं रूपककारेण विहितं। यतोहि प्रकाशो विलीयते रङ्गात् इति पटक्षेपो भवति, सर्वे निष्क्रान्ताः इति रङ्गनिर्देशो नास्ति, किन्तु प्रकाशो लुप्यते इति एतादृशः रङ्गनिर्देशः वर्तते इति नवीना रीतिर्वर्तते। अन्यत्र च ध्रुवागीतीनां निवेशः प्रायशः प्रत्यङ्कं विहितः इति पारम्परिकी रीतिरपि पालिता इति क्वचित् परम्परा, क्वचित् च आधुनिकी रीति इति समन्वयः उभयोरपि कृतः। महान् परिश्रमः कृतः। नाट्ये च स्वकीया दक्षतापि प्रमाणिता इति सर्वथा अभिनन्द्यते। वसन्तकुमार एम् भट्ट महोदयः महापण्डितः वर्तते। महान्ति कार्याणि अनेन गवेषणाक्षेत्रे, संस्कृतसाहित्यगवेषणाक्षेत्रे, विशेषतः पाण्डुलिपिविज्ञानविषये, कालिदासस्य पाण्डुलिपीनां विषये विहितानि। अस्य इयं नैपुणी इदं प्रथमतया दृष्टिगोचरी जायते इति सर्वथा अभिनवोन्मेषः संस्कृतसाहित्ये भवति इत्युक्त्वा अत्रैव विरमामि। सर्वेभ्यो धन्यवादाः।